कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते दशमस्कन्धे अथ षट्पञ्चाशत्तमोऽध्यायः। श्रीशुक उवाच सत्राजितस्वतनयां कृष्णाय कृतकिल्बिषः शमन्तकेन मणिना स्वयम् उद्यम्य दत्तवान्। राजोवाच सत्राजित किमकरोत् ब्रह्मन् कृष्णस्य किल्बिषं शमन्तक कुतस्तस्य कस्माद्दत्ता सुता हरेः। श्रीशुक उवाच आसीत् सत्राजितः सूर्यो भक्तस्य परमः सखा प्रीतस्तस्मै मणिं प्रादात् सूर्यस्तुष्टः शमन्तकं स तं बिभ्रन्मणिं कण्ठे भ्राजमानो यथा रविः प्रविष्टो द्वारकां राजंस्तेजसा नोपलक्षितः तं विलोक्य जना दूरात् तेजसा मुष्टदृष्टयः दिव्यतेक्षैर्भगवते शशंसु सूर्यशङ्किताः। नारायण नमस्तेस्तु शङ्खचक्रगदाधर दामोदरारविन्दाक्ष गोविन्द यदुनन्दन एष आयाति सविता त्वां दिदिक्षुर्जगत्पते मुष्णन् गवस्तिचक्रेण नृणां चक्षुंषि तिग्मगुः नन्वविच्छन्ति ते मार्गं त्रिलोक्यां विवदर्शवाः ज्ञात्वाद्य गूढं यदुषु द्रष्टुं त्वां यात्यज प्रभो। श्रीशुक उवाच निशम्य बालवचनं प्रहस्याम्बुजलोचनः प्राहनाशौ रविर्देव सत्राजिन्मणिना ज्वलन् सत्राजित् स्वगृहं श्रीमत् कृतकौतुकमङ्गलं प्रविश्य देवसदने मणिं विप्रेण वेशयत् दिने दिने स्वर्णभारान् अष्टौ ससजति प्रभो दुर्भिक्षयान् मार्यरिष्टानि सर्पाधिव्याधयो शुभाः न सन्ति मायिनस्तत्र यत्रास्तेभ्यर्चितो मणिः स याचितो मणिं क्वापि यदुराजाय शौरिणा नैवार्थकामकप्रादात् याञ्चा भग्नमतर्कयन् तमेकदा मणिं कण्ठे प्रतिमुच्य महाप्रभं प्रसेनो हयमारुह्य मृगयां व्यचरद्वने प्रसेनं सहयं हत्वा मणिमाच्छिद्य केशरी गिरिं विषञ्जाम्बवता निहतो मणिमिच्छता सोऽपि चक्रे कुमारस्य मणिं क्रीडनकं विले अपश्यन् भ्रातरं भ्राता सत्राजित्पर्यतप्यत प्राय कृष्णेन निहतो मणिग्रीवो वनं गतः भ्राता ममेति तच्छ्रुत्वा कर्णे कर्णे जपञ्जनाः भगवांस्तदुपश्रुत्य दुर्यशो लिप्तमात्मनि म्राष्टुं प्रसेनपदवीम् अन्वपद्यत नागरैः हतं प्रसेनमश्वं च वीक्ष्य केशरिणा वने तं चाद्रिपृष्ठे निहतं ऋक्षेण ददशुर्जनाः ऋक्षराजविनं भीमम् अन्धेन तमसावृतम् एको विवेश भगवान् अवस्थाप्य वहि प्रजाः तत्र दृष्ट्वा मणिश्रेष्ठं बालक्रीडनकं कृतं हर्तुं कृतमतस्तस्मिन् अवतस्थेर्भकान्तिके तमपूर्वं नरं दृष्ट्वा धात्री चुक्रोशभीतवत् तच्छ्रुत्वाभ्यद्रवत् क्रुद्धो जाम्बवान् वलिनाम्बरः स वै भगवता तेन युयुधे स्वामिनात्मनः पुरुषं प्राकृतं मत्वा कुपितो नानुभाववित् द्वन्द्वयुद्धं श्रुतुमलम् उभयोर्विजिगीषतोः आयुधाश्मद्रुमैदोर्भिः कव्यार्थेष्येनयोरिव आसीतद् अष्टाविंशाहम् इतरेतरमुष्टभिः व्रजनिष्पेषपुरुषैर्रविश्रममहर्निशं कृष्णमुष्टिविनिष्पात निपिष्टाङ्गोरुवन्धनः क्षीणसत्त्वस्विन्नगात्रस्तमाहातीव विस्मितः जाने त्वां सर्वभूतानां प्राण ओजसहो बलं विष्णुं पुराणपुरुषं प्रभविष्णुमधीश्वरं त्वं हि विश्वसृजां स्रष्टा सृजानामपि यच्च सत् कालकलयतामीशः पर आत्मा तथात्मनां यस्यैषदुत्कलितरोषकटाक्षमोक्षैर्वृत्मादिशक्षुवितनकृतिमिङ्गलोब्धिः सेतुः कृतश्वयस उज्ज्वलिता च लङ्का
रक्षशिरांसि भुवि पेतुरिक्षतानि इति विज्ञातविज्ञानं ऋक्षराजानमच्युतः व्याजहार महाराज भगवान् देवकीसुतः अभिमृश्यारविन्दाक्षः पाणिना शङ्करेण तं कृपया परया भक्तं प्रेमगम्भीरया गिरा मणिहेतोरिह प्राप्ता वैमक्षपते विलं मिथ्याभिशापं प्रमजन् नात्मनो मणिना मुना इत्युक्त स्वां दुहितरं कन्यां जाम्बवतीं मुदा अर्हणार्थं स मणिना कृष्णायोपजहारः अदृष्ट्वा निर्गमं शौरैः प्रविष्टस्य विलं जनाः प्रतीक्ष द्वादशाहानि दुःखिता स्वपुरं ययुः निशम्य देवकी देवी रुक्मिण्यानकदुन्दुभिः सुहदो ज्ञातयो शोचन् विलात् कृष्णमनिर्गतं सत्राजितं सपन्तस्ते दुःखिता द्वारकौकशः उपतस्थुर्महामायां दुर्गां कृष्णोपलब्धये तेषां तु देव्युपस्थानात् प्रत्यादृष्टा सा स च प्रादुर्बभूव सिद्धार्थः सदारो हर्षयन् हरिः उपलभ्य हृषीकेशं मृतं पुनरिवागतं सह पत्न्या मणिग्रीवं सर्वे जातमहोत्सवाः सत्राजितं समाहूय सभायां राजसन्निधौ प्राप्तिं चाख्याय भगवान् मणिं तस्मै न वेदयत् स चातिव्रीडितो रत्नं गृहीत्वा वाङ्मुखस्ततः अनुतप्यमानो भवनम् अगमत्स्वेन पाप्मना सोऽनुध्यायस्तदेवाघं बलवद्विग्रहाकुलः कथं रज्यात्मरजः प्रसीदेद्वाच्युत कथं किं कृत्वा साधु मह्यं स्यान् न शपेद्वा जनो यथा अदीर्घदर्शनं क्षुद्रं मूढं द्रविणलोलुपं दास्ये दुहितरं तस्मै श्रीरत्नं रत्नमेव च उपायोऽयं समीचीनस्तस्य शान्तिर्न चान्यथा एवं व्यवसितो बुद्ध्या सत्राजिस्वसुतां शुभां मणिं च स्वयमुद्यम्य कृष्णायोपजहारः तां सत्यभामां भगवान् उपये मे यथाविधि बहुविर्याचितां शीलरूपौदार्यगुणान्वितां भगवानाहनमणिं प्रतीच्छामो वयं नृप तवास्तां देवभक्तस्य वयं च फलभागिनः। जय जय स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे स्यमन्तकोपाख्याने षट्पञ्चाशत्तमोऽध्यायः श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।